ఇట్లా అడ్డం జరగవు అందరు గిట్ ఉంటుంది గిట్లా కొంచెం దూరం ఉంటుంది దూరంగా వేడలు ఇక్కడ ఉన్నాయి लक्ष्मीनारायणाभ्य नमः उमामहेश्वराभ्य नमः पानीरण्यगर्भाभ्य नमः श्रीवल्लभाभ्य नमः अरुन्धदेवतिष्ठाभ्य नमः सीतारामाभ्य नमः वरसिद्धिविनायकस्वामिने नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव आचर्यज्ञानानायज्ञ विघ्नाचमानं कृत्वा अस्तं प्रक्षाल्य नेत्राचमानं कृत्वा केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः सूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करशराय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनन्ताय नमः निषोत्तमाय नमः लोकजाय नमः नारायणाय नमः चराय नमः जनार्दनाय नमः उपेन्द्राय नमः प्रणवस्य परमनिकरणात्मनिकता देवी गायत्री चक्रप्राणायामे विनियोगः ब्रह्मभोर्भवत्पुरा ममुपादुर्दक्षेन्द्वर परमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभार्थते अर्थत्याक्षुवेदिने मङ्गले शोभने मुहूर्ते अजमतिव्याज्ञम् अद्यतिथिः अष्टम्यां स्तवादः शुभवादने शुभनक्षत्रे शुभयोगे शुभकरणे एवं विजयनिष्ठायां स्यां शुभद्रोत्सवस्य कृतिभक्तोद्भवस्य भगवन्त मंशोद्भवस्य विद्यासागरं लक्ष्मी सरोजनानां नियन्तस्वरूपस्य कुमारं लक्ष्मी दीप्तीनामदैति सह कुटुम्बानां मानस्य गोत्रोद्भवस्य लक्ष्मी सौभाग्यवती गंगोभाइनां नानानां गोत्रोद्भवस्य नानानां जन्मोत्तीर्णस्य प्रभुत्वस्य शक्तिस्य शाश्वतवर्गस्य क्षेमस्थैर्यधैर्य विजयवीर्यभयायुरारोग्यैश्वर्यामिच्छतुन्तमात्मकाममोक्ष चतुर्विधविश्ये अस्तु संकल्पः गणेश श्लोके विष्णुकण्ठे दस्मा स्थिता स्थितो ब्रह्मा मध्ये मातृगणाधिप मोक्षौ सागरा सर्वे तद्दीपां सुन्धरा तद्वेदो यावेदुर्वेदो अंगैकैता सर्वे कलशान्तमाश्रिता अत्र गायत्री सावित्री सरस्वती शान्ति पुष्टि पुष्टिकरिता आयातदेव पूजा कंदरितक्षयकारका गंगे च मुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि कुरु कलशस्थितवरुणाय नमः सकलपूजापूर्णाक्षेत्रे प्रदीताजदुष्पदे अष्टापदीनोपदी भूषी सहस्राक्षर परमेभ्योमनुगणाधिपति गौरी देवताय नमः एतैरुद्धाक्षरपुष्पैरभ्यर्था नमस्करोमि गजाननं भूतगणाधिसेवितं कवित्तजम्बोपलसारभक्षणं उमातुलं शोकविनाशकारकं नमामि विघ्नेश्वर पादस्नानं नमामि यस्यक्षाजिनुता आपो जनयदाजनः औपचारिकस्नानं समर्पयामि अभिषेकं कुर्यात् ओम नम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं महतासि त्वमेव सर्वं कल्पितं ब्रह्मासि साक्षादात्मा नित्यमृतं वच्मि सत्यं वच्मि अमत्वं माम वक्तारम् अवश्रोतारम् अवधातारम् अबाधातारम् अवानुच्छार्मोशिष्यमवश्यातात् अपरस्तात् अवदक्षिणात् चोर्ध्वात् सर्वतो मां पाहि पाहि समन्तात् त्वं मान्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः सच्चिदानन्दात्योऽसि प्रत्यक्षं जैनं तत्त्वतिष्ठति सर्वं जैनं वैनयमिष्यति सर्वं जैनं तैप्रत्येति त्वं भूमिरापो नरो निरो नभः चत्वारस्तो नित्यं शक्तित्रयात्मकः त्वां योगिनोऽध्याय नित्यं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिपुरमुच्चार्यावरणादिं तदनन्तरम् अनुस्वारपतः अत्यन्तनिष्ठं दारेण रुद्धं यत्त्वमनुसृतं गणाधिपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुनम्भोदराय एकदन्ताय विघ्नविनाशन्ताय श्रीवर्धमूर्तये नमो नमः अभिषेकस्नानं समर्पयामि वस्त्रम् अभिवस्त्राः सुदुगाः नियमाः चन्द्रावर्तवेणन्याग्रश्वान् रदिनो एव सोमा वस्त्रोपवस्त्रार्थे यज्ञोपवितार्थे गन्धद्वारान्दुरादनिशां नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां
तामिलोकवेश्रियं ऐहिकभोगे परिगेतभावं ध्यायाति परिपालमान अस्तग्नो विश्वाभीनां विद्वान्मातुमातुं सम्परिपात विश्वतः यागं महागणाधिपतये नमः जलेन प्रदक्षिणं समर्पयामि अक्षतेन देववन्दनं समर्पयामि हस्तेन आत्मरक्षां धारयामि नेत्ररक्षां धारयामि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् गणाम्बिकाय नमः प्रमदपदे नमस्ते स्तम्भोदराय अनन्ताय विघ्नविनाशाय सुताय श्रीवर्धमूर्तये नमो नमः यानि कानि पापानि जन्मानि कृतानि तानि विनश्यन्ति पदक्षरपदे पदे पापोत्पादकरणाहं पापात्मा पापसम्भवात् आयुनां कृपयादेव शरणागतवत्सला अन्यथा शरणनास्ति शरणा तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर गतं गतं पापं गतं धार्यमेव च आगतात्मसम्पत्ति क्षम्यता परमेश्वर रूपं देहि देहि यशोति दुषोति ఒకసారి చెప్పండి కొట్టండి గణపయ్య నీకంటు నేనయ్య ఉండ్రాల మీదికి దండు పంపయ్య కమ్మని నయ్యైన కడుముద్ద పప్పైన బొజ్జ నిండా ఆకిలి పొలచి గెలుచు మోరయ మోరయ దేవుడో గజానన భగవానికి శత్రుక్షయం మిత్రోర్వర్జనం ధనం బహుపుత్రలాభం శత సంవత్సరాణం మంగళం దీర్ఘమాయుః నమో నమో భవతి జాయమానో నామ కీర్తితాగ్రే భాగంఖేవేభ్యోదదాధ్యాయం చంద్రమాః స్థిరతి దీర్ఘమాయుః రోచనో రోచమాన శోభన శోభమాన కళ్యాణః శతమానం భవతి కదాయు ప్రశతేంద్రియే ఆయుష్యేవేంద్రియే ప్రతిష్టతి సుసుందరార్థార్థానందో वेदोक्तं परिपूर्ण आयुष्याभिवृद्धिरस्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु शतमानम् గణం